हरि ओम्। सर्वेभ्यः नमो नमः। अद्य अहं डॉक्टर अनिल कुमार शर्मा, प्राध्यापकः राजकीय वरिष्ठोपाध्यायः संस्कृतविद्यालयः भवतां कृते तद्धिते ठञधिकारप्रकरणं पाठयामि। एतस्य नाम आर्हीयाः अपि अस्ति, आर्हीयप्रकरणमपि अस्ति। एतस्य प्रकरणस्य प्रथमं सूत्रं वर्तते प्राग् वहते ठञ्। अत्र सूत्रविभागः प्राक् वहतेः ठञ् इति। प्राक् वहते इत्यत्र जस्त्वसन्धियुक्तं पदं दृश्यते। ककारस्य गकारे भूत्वा प्राग् वहतेः। वहतेः ठञ् अत्र सत्त्वष्टुत्वसन्धिः वर्तते। अधिकारसूत्रमिदम्। एकं सूत्रमस्ति तेन तुल्यं क्रिया चेद्वतिः इति सूत्रम् अग्रे आगमिष्यति। वतिं वक्षति वति ततः प्राक् ठञ् यदि क्रियते, तस्मात् सूत्रात् प्राक् ठञ् यदि क्रियते, ठञ् इत्यस्य अधिकारः अस्ति। अर्थात तेन तुल्यं क्रिया चेद्वति इति सूत्रात् प्राक् सूत्रैः अर्थनिर्देशे क्रियमाणे न तु प्रत्ययनिर्देशे सति ठञ् प्रत्ययः स्यात् इति तात्पर्यः। पुनः सूत्रं वर्तते तेन क्रीतं। तेन एकं पदं तृतीयान्तं, क्रीतम् इति क्तय प्रत्ययान्तं प्रथमान्तं पदम्। एवं सूत्रविभागः अस्ति। विधिसूत्रमिदं। विधिं करोति, ठञ् प्रत्ययं करोति, अतः विधिसूत्रम्। एतस्य अर्थः अस्ति तेन इति तृतीया समर्थात् क्रीतम् इत्यर्थे ठञ् प्रत्ययः स्यात् इत्यर्थः। तेन इति तृतीयान्त समर्थः अस्ति, तृतीयान्त समर्थात् क्रीतम् इत्यर्थे ठञ् प्रत्ययः स्यात्। एतस्य उदाहरणं सप्तत्या क्रीतं साप्तिकं, प्रस्थेन क्रीतं प्रास्थिकम् एतद्द्वयमस्ति। सप्तत्या क्रीतम् इत्यर्थे सप्तति टा इत्यस्मात् तेन क्रीतं, सप्तमी टा इत्यस्मात् तेन क्रीतम् इति ठञ् प्रत्यये अनुबन्धलोपे कृतदि समासाश्चेति प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिको इति सुप्लुगि तद्धिते स्वचामादेः इति आदिवृद्धौ ठञ् प्रत्यय इयेत् अस्ति, अतः तद्धिते स्वचामादेः। ठस्य इकः इति ठस्य इकादेशे साप्तति इक् इति जाते। यचिभम् इति भयसंज्ञायां यस्यति च इति इकारस्य साप्तति तकारोत्तरवर्ती इकारस्य लोपे साप्तत इक् स्वादिकार्यकरणेन साप्ततिकम् इति रूपं सिद्धं भवति। एवमेव प्रास्थिकं प्रस्थेन क्रीतम् इत्यर्थे प्रस्थ टा इत्यस्मात् ठञ् प्रत्यये अनुबन्धलोपे कृतदि समासाश्च प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिको इति टा इत्यस्य सुप् प्रत्ययस्य लोपे तद्धितेश्चामादे इति आदिवृद्धौ ठ इत्यस्य इकादेशे ठस्यक इति नियमेन यचिवम् द्वारा भयसंज्ञा यस्यति च द्वारा अकार थकारोत्तरवर्ती अकारस्य लोपे स्वादिकार्यकरणेन प्रास्थिकम् एतदपि सिद्धं भवति। एतस्य अन्य उदाहरणानि अपि सन्ति, यथा गोपुच्छेन क्रीतं गौपुच्छिकम्, अशीत्या क्रीतं आशीतिकम्, षष्ठ्या क्रीतं साष्ठिकम्, पणेन क्रीतं पाणिकम्, पादेन क्रीतं पादिकम्, मासैः क्रीतं मासिकम्, वस्त्रेण क्रीतं वास्त्रिकम्। एतानि उदाहरणानि अपि तेन क्रीतम् इत्यस्य एव सन्ति। यथा अनयोः द्वयोः सिद्धिः सञ्जाता तद्वत् एतेषामपि भविष्यति। अग्रे सूत्रं वर्तते तस्येश्वरः। गुणसन्धियुक्तम् इदं सूत्रं
तस्येश्वरः, तस्य ईश्वरः। अकारिकार्य स्थाने एकारः गुणः अस्ति। अत्र सूत्रविभागे पदद्वयं तस्य एकम् ईश्वर इति द्वितीयम्। तस्य इति षष्ठ्यन्तं पदं वर्तते। सर्वभूमि, अग्रे अस्य तात्पर्यमस्ति सर्वभूमि पृथिवीभ्याम् अणयौस्तः। सर्वभूमि पृथिवीभ्याम्, सर्वभूमिश्च पृथिवी च सर्वभूमि पृथिवी ताभ्याम् सर्वभूमि पृथिवीभ्याम् अणयौस्तः, अर्थात सर्वभूमि पृथिवीभ्याम् तस्य ईश्वरः इत्यर्थे क्रमात् अण अय च प्रत्ययौ भवतः। अर्थात सर्वभूमि शब्दात् अण प्रत्ययः स्यात्, पृथ्वी शब्दात् अय प्रत्ययः स्यात् इति अर्थः। अण प्रत्यये सर्वभूमेः ईश्वरः इत्यर्थे सार्वभौमः, पृथिव्याः ईश्वरः इति पार्थिवः एवं भविष्यतः। अनुशतिकादीनां च, अनुशतिकादीनाम् एकं पदं च इति द्वितीयं पदम्। एतत् सूत्रं पूर्वमपि पठितमस्ति। एतत् सूत्रं शैक्षिक प्रकरणे आगतमस्ति। तत्रापि एतस्य अर्थः व्याख्या इत्यादिकं सञ्जाता। वरदराज महोदय पुनः प्रसंगवशात् एतत् सूत्रं पठितवान् अस्ति। पुनः स्मारयितुम्, एसाम् इत्युक्ते अनुशतिकादीनां शब्दानाम्, अनुशतिकादिगणे ये शब्दाः पठिताः तेषां शब्दानाम्। अनुशति शब्दः आदौ येषां ते अनुशतिकादयः तेषाम् अनुशतिकादीनाम्, अर्थात एषाम् उभयपद वृद्धि भवति यति णिति कृति च तद्धिते। यत् तद्धित प्रत्यय परे, णित तद्धित कित तद्धित प्रत्यय परे। उभय पद वृद्धि, उभय पद वृद्धिं करोति विधिं करोति अतः विधि सूत्रमिदम्। सर्वभूमेरीश्वरः सार्वभौमः, पृथिव्याः ईश्वरः पार्थिवः। अनयो द्वयोऽपि सिद्धिं पश्यामः। सार्वभौमः, सर्वभूमेरीश्वरः अर्थात चक्रवर्ती राजा इत्यर्थे सर्वभूमि, अत्र षष्ठी अस्ति तो सर्वभूमि ङस् इत्यस्मात् तस्येश्वरः इति अणप्रत्यये अनुबंध लोपे सर्वभूमि ङस् ए इति जाते प्रातिपदिक संज्ञा कर्तरित समासाश्च सुपो धातु प्रातिपदिकयो इति सुपो लोक। अत्र सुप किमस्ति ङस् इत्यस्य लोप भविष्यति। सर्वभूमि ए इति जाते, सर्वभूमि शब्द है अनुशतिकादिगणे पठितः है अतः अनुशतिकादीनां च इति सूत्रेण सर्वभूमि इत्यनयोः शब्दयोः आद्यचो वृद्धि। तो सर्व इत्यत्र आदि अच अस्ति, सकारोत्तरवर्ती अकार है तो अकारस्य आ भविष्यति सूत्रेण। और भूमि इत्यस्य बकारोत्तरवर्ती दीर्घ उकारे अस्ति तस्य उकारस्य स्थाने वृद्धि भविष्यति औ। तो सार्वभौमी, सार्वभौमी ए भविष्यति, ऐसा स्थिति अस्ति। सार्वभौमी ए यचिबम इति भयसंज्ञायां यस्येति च इति इकार लोपे स्वादिकार्यकरणेन सार्वभौम इति रूपं सिद्धं भवति। एवमेव पृथिव्याः ईश्वरः पार्थिवः राजा इत्यर्थे पृथ्वी ङस् इत्यस्मात् तस्येश्वरः इति सूत्रेण अण अय प्रत्यये अनुबंधलोपे प्रातिपदिक संज्ञा सुपो धातु प्रातिपदिक द्वारा शुभ लुकी ङस् इत्यस्य लुकी तदितेषु चामादे इति सूत्रेण ऋकारस्य आकारे वृद्धौ उरणरपर इति रपरत्वे पार्थिवी ए यचिवम द्वारा भयसंज्ञा यस्येति च द्वारा ईकारस्य लोपे पार्थिव पुनः एकदेश विकृत मनन्यवत इति न्यायात् प्रातिपदिकत्वात् स्वादिकार्ये पार्थिव इति रूपं सिद्धं भवति। अग्रे सूत्रं वर्तते पंक्ति विंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टि सप्तत्यशीति नवति शतम्। पुनः
पंक्ति विंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्तत्यशीति नवति शतम्। अत्र एकमेव पदमस्ति सूत्र समाहार द्वन्द्वात्मकं पदं। समाहार द्वन्द्व समासयुक्तं पदमस्ति। निपातनं करोति अतः विधिसूत्रम्। पंक्तिश्च विंशतिश्च त्रिंशच्च चत्वारिंशच्च पञ्चाशच्च षष्टिश्च सप्ततिश्च अशीतिश्च नवतिश्च शतञ्च एषां सर्वेषां समाहारः पंक्ति विंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्तत्यशीति नवति शतम् इति भवति। समाहार द्वन्द्वः तदस्य परिमाणम् इत्यर्थे पंक्त्यादीनां दशानां समाहार द्वन्द्वः अस्ति। तदस्य परिमाणम् इत्यर्थे पंक्त्यादयः शब्दाः निपात्यन्ते। पंक्त्यादयः दश शब्दाः स्व स्व विशिष्टार्थेषु रूढाः अर्थात् लोके प्रचलिताः सन्ति। रूढा इत्युक्ते लोक प्रचलिताः। प्रकृत सूत्रे अर्थात पंक्ति विंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्तत्यशीति नवति शतम् इति सूत्रे एतेषां दश शब्दानां निपातनं कृतमस्ति। तात्पर्यम् इदम् अस्ति यत् मुनिवर पाणिनिः प्रकृति प्रत्ययान् तथा अन्य कार्याणि स्वयमेव संपाद्य प्रयोगार्ह इत्युक्ते प्रयोग योग्य दश शब्दान् अत्र प्रस्तुतवान्। एतेषां दश शब्दानां वयं सिद्धिं कुर्मः। प्रथमम् अस्ति अस्य वृत्तौ केवलम् एतदेव लिखितम् एते रूढी शब्दाः निपात्यन्ते। लोकप्रचलित शब्दाः निपातनात् सिद्ध्यन्ति इति तात्पर्यम्। तत्र प्रथमं पदं वर्तते पंक्ति। पंक्तिः एकं वैदिकं छन्दः अपि अस्ति यस्मिन् पञ्चपादाः प्रतिपादम्। पंक्तिछन्दसि कति पादाः भवन्ति? पञ्चपादाः भवन्ति। प्रतिपादम् अष्टौ अक्षराणि भवन्ति। तो अष्ट पञ्च चत्वारिंशत् अक्षराणि भवन्ति पंक्तिछन्दसि। पञ्चपादाः परिमाणम् अस्य इति पंक्ति। पञ्चञ्जस् इत्यस्मात् तदस्य परिमाणम् इत्यर्थे निपातनात् ति प्रत्यये प्रातिपदिकत पंचन जस ति प्रातिपदिकत्वात् सुपो धातु इति जस इत्यस्य लोकी स्थिति भवति पंचन ति। प्रकृतेः टी भागस्य पंचन इत्यत्र अनिति टी भागस्य लोपे नस्तदितेति पंचति एषा स्थितिः भवति। चोकु इति चकारस्य कुत्व ककारकरणेन पंक्ति इति भवति। निमित्तापाये नैमित्तिकस्याप्यपाये इति न्यायेन यकारस्य नत्वं भवति पनकति। यतो कारणे नष्टे सति यकारः मूल अवस्थायाम् आगच्छति नकारे इत्यस्य तात्पर्यमस्ति निमित्तस्य अर्थात् कारणस्य अपाये सति नाशे सति नैमित्तिकस्य अर्थात् कार्यस्यापि अपाये नाशः भवति। अत्र कुत्वं चोकु द्वारा यदा कुत्वं भवति तदा चेतु गतः तो नकारे अपि मूल अवस्थायाम् आगच्छति नैरूपेण पनकति इति स्थितिः भवति। नश्चापदान्तस्य जलिति है पदान्तस्य अनुस्वारे है पदान्त नकारस्य अनुस्वारस्य ययि परसवर्णे इति अनुस्वारस्य ङकारे परसवर्णे पंक्ति भवति। तस्य स्वादिकार्यकरणेन पंक्तिः इति रूपं सिद्धं भवति। अत्र ति प्रत्ययः टिलोपः अनितिलोपः एतत् कार्यद्वयं निपातनात् ज्ञातव्यम्। ति प्रत्यय पुनः अनिति भागस्य लोपः इति कार्यद्वयं निपातनात् भवति सूत्रेण। द्वितीयम् उदाहरणं विंशतिः द्वौ दशतौ परिमाणमस्य संघस्य इति अर्थे द्विदशत् शब्दात् तदस्य परिमाणम् अस्य इत्यर्थे पंक्ति विंशति इत्यादि सूत्रेण
निपातनात् शतिच् प्रत्यये अनुबन्धलोपे प्रकृतेः विन इत्यादेशे च इति कार्यद्वयस्य निपातनं भवति। तो विंशति अर्थात द्विदशत स्थाने, ये प्रकृति अस्ति द्विदशत, तस्य तु विनादेश और शतिच् प्रत्यय अनुबन्धलोप शति, विंशति नस्य अनुस्वारे अनुस्वारस्य अनुस्वारे करणेन विंशति स्वादिकार्ये विंशतिः इति रूपं सिद्धं भवति। मति शब्दवत् एतस्य उच्चारणं भवति। मतिः विंशतिः। त्रिंशत् त्रयोदशतः परिमाणम् अस्य इत्यर्थे त्रिदशत् शब्दः अस्ति। त्रिदशत् यतो त्रयोदशतः परिमाणम् अस्य इसे अर्थः अस्ति। त्रिदशत् इत्यस्मात् पंक्ति इत्यादिना सूत्रेण निपातनात् शत् प्रत्यय भवति। प्रकृतेश्च त्रिन सर्वादेशे अर्थात त्रिदशति स्थाने संपूर्णस्य स्थाने त्रिनादेश भवति। त्रिनादेश शत् प्रत्यय त्रिंशत् नश्चापदान्तस् जलि इति नस्य अनुस्वारे त्रिंशत् स्वादिकार्य करणेन सुआगच्छति हलङ्ग्याभ्यो लोपः भवति। त्रिंशत् इति रूपं सिद्धं भवति। अस्य उच्चारणमपि स्त्रीलिङ्गे सरित् शब्दवत् क्रियते। सरित् सरितौ सरितः एवं भवति। त्रिंशत्। चत्वारिंशत् चत्वारो दशतः परिमाणम् अस्य इत्यर्थे चतुर्दशत् शब्दात् पंक्ति विंशति इत्यादि सूत्रेण निपातनात् शत् प्रत्यये प्रकृतेश्च अर्थात चत्वारिन् समस्त चतुर्दशति स्थाने चत्वारिनादेश। तो चत्वारिंशत् नस्य अनुस्वारे स्वादिकार्ये चत्वारिंशत् इति रूपम्। एतस्य उच्चारणमपि सरितुवत् भविष्यति। स्त्रीलिङ्गे। पञ्चाशत् पञ्चदशतः परिमाणम् अस्य इत्यर्थे पञ्चदशत् शब्दात् पंक्ति विंशति इत्यादिना सूत्रेण निपातनात् शत् प्रत्यये पंचदशत् स्थाने पंचा इति सर्वादेशे। तो पंचाशत् स्वादिकार्य करणेन पंचाशत्। एतस्य उच्चारणमपि स्त्रीलिङ्गे सरित् शब्दवत् भविष्यति। षष्टिः षड्दशतः परिमाणम् अस्य संघस्य इत्यर्थे षष्टिः षड्दशत् शब्दात् पंक्ति विंशति इत्यादिना सूत्रेण ति प्रत्यये षड्दशतः स्थाने षड्दशत् इत्यस्य स्थाने सस् इत्यादेशे। तो सस् और ति निपातनात् पद संज्ञाया अभावात् जस्त्वाभावे सस्ति और इष्टुनास्तु करणेन तकारस्य टकारेण षष्ठी स्वादिकार्ये षष्टिः। एतस्य उच्चारणं मति शब्दवत् भवति। सप्ततिः सप्तदशतः परिमाणम् अस्य संघस्य इति सप्ततिः। सप्तदशत् शब्दात् पंक्ति विंशति इत्यादिना सूत्रेण निपातनात् ति प्रत्यये सप्तदशत् स्थाने सप्त इत्यादेशे। तो सप्तति स्वादिकार्य करणेन सप्ततिः इति रूपं सिद्धं भवति। अशीतिः अष्टदशतः परिमाणम् अस्य संघस्य इति अशीतिः। अष्टदशत् शब्दात् निपातनात् सूत्रेण ति प्रत्यये अष्टदशत् स्थाने अशि इत्यादेशे अशीति स्वादिकार्य करणेन अशीतिः इति रूपं सिद्धं भवति। एवमेव नवतिः नवदशतः परिमाणम् अस्य संघस्य इति नवति। नवदशत् शब्दात् निपातनात् ति प्रत्यये नवदशत् इति प्रकृति स्थाने नव इत्यादेशे नवतिः स्वादिकार्य करणेन नवतिः इति रूपं सिद्धं भवति। शतम् अन्तिमम् उदाहरणम् दश दशतः परिमाणम् अस्य संघस्य इति शतम्। दश दशत् शब्दात् तय प्रत्यये दश दशत् स्थाने अर्थात प्रकृतेः स्थाने श इति आदेशे। तो शय आदेश तय प्रत्यय शत सर्वादेश करणेन स्वादिकार्ये सुवममि पूर्वकरणेन शतम् इति रूपं सिद्धं भवति। अत्र विशेषेण ध्यातव्यं भवति शतशब्दं विहाय शेषाः विंशत्यादयः सर्वेपि शब्दाः स्त्रीलिङ्गे प्रयुज्यन्ते। शतशब्दः नपुंसकलिङ्गः परन्तु
एतेषां सर्वेषाम् एकवचने एव प्रयोगः भवति, न तु संख्येय अनुसारम्। अर्थात विशेष्य, यद्यपि संख्यावाचक शब्दाः विशेषणानि भवन्ति, एतेषां वचनादिकं विशेष्यानुसारं भवेत्, किन्तु अत्र विशेष्यानुसारम् एतेषां प्रयोगः द्विवचने बहुवचने वा न भवति। यथा गवां विंशतिः, अत्र एकवचनम् अस्ति, विशेष्यमस्ति गौ, बहुवचनं, तो बहुवचनवत् अत्र बहुवचनं नास्ति। ब्राह्मणानां 30, फलानां 100, परन्तु यदा समूहस्य द्वित्वस्य बहुत्वस्य वा विवक्षा भवति तदा द्विवचनमपि भवति बहुवचनमपि, एतद्द्वयमपि भवति। एकवचनमेव न, अपितु द्विवचन बहुवचनेपि भवतः। यथा गवां 22, अत्र द्विवचनम् आगतम्, 20 विंशति विंशतयः। छात्राणां 32, अत्र द्विवचनम् आगतम्। फलानां 300, अत्र बहुवचनम् आगतम्। संघ संघिनो अभेदं कृत्वा 20 गावः, 30 ब्राह्मणाः, 100 फलानि इत्यादयः संख्येयपरका प्रयोगाः अपि भवन्ति। अस्तु, स्पष्टम्? अग्रे तदर्हति, अग्रिमं सूत्रं वर्तते तदर्हति, तद् अर्हति। तदिति द्वितीयान्तं पदमस्ति, अर्हति इति क्रियापदमस्ति। अर्हति इत्यस्य अर्थः भवति लब्धुं योग्यो भवति। विधिसूत्रमिदं लब्धुं योग्यो भवति इत्यर्थे द्वितीयान्तात्, तदिति द्वितीयान्तमस्ति, द्वितीयान्तात् ठयादयः स्युः। श्वेतछत्रम् अर्हति, लब्धुं योग्य अर्थे भवति इत्यर्थे ठयादय अन्य प्रत्ययाः अपि आदौ ठय आदयः अन्येपि भविष्यन्ति, न केवलं ठय, ठगादि अपि भविष्यति। श्वेतछत्रम् अर्हति, श्वेतछत्रिकः। श्वेतछत्रम् अर्हति इत्यर्थे श्वेतछत्र अम् इत्यस्मात् तदर्हति इत्यनेन सूत्रेण लब्धुं योग्यः इत्यर्थे आर्हादगोपुच्छ संख्या परिमाणात् ठक् एकं सूत्रमस्ति। सिद्धान्तकौमुद्यां पठितम् एतत् सूत्रम् अस्मिन्नेव प्रकरणे। इति ठक् प्रत्यये अनुबन्धलोपे श्वेतछत्र ठे कृतति समासास्येति प्रातिपदिक संज्ञा सुपो धातु प्रातिपदिको इति ठस्य एकादि। सुब्लुकि, सुब् किमस्ति अत्र? अम् इत्यस्य लुकि। तो श्वेतछत्र ठे ठस्येकः इति सूत्रेण एकादेशे। अत्र ठक् प्रत्यय कित् अस्ति, तो किदिच्च इति आदिवृद्धि भविष्यति। तो श्वेत इति एकारस्य स्थाने ऐकारः आदिवृद्धि भविष्यति। श्वैत, श्वैतछत्रि। तो श्वैतछत्र एक यचिवं द्वारा भयसंज्ञा यस्यति चेदोर आकार लोपे श्वैतछत्रिक स्वादिकार्यकरणेन श्वैतछत्रिकः। एवमेव प्रस्थम अर्हति इति प्रास्थिके अपि यथावत् सिद्धं भविष्यति। अग्रिमं सूत्रं वर्तते दण्डादिभ्यो यत्। दण्डादिभ्यः एकं पदं, यत् इति द्वितीयं पदं। दण्ड शब्दः आदौ येषां ते, अथवा दंड शब्द है आदि ही येषां ते दंडादयः तेभ्यः दंडादिभ्यः। तद्गुण संविज्ञान बहुव्रीहि समासः है। अत्रापि विधिसूत्रं यत् विधिं करोति विधिसूत्रमिदम्। एतस्य सूत्रस्य अर्थः अस्ति तदिति द्वितीयान्तम् अर्हति इत्यर्थे दंडादिगण पठित शब्देभ्यो यत् प्रत्ययः स्यात्। दंडादिगण पठित शब्देभ्यः के सन्ति दंडादिगण मध्ये? दण्डः, दंड, मुसल, मधुपर्क, कषा, अर्घ, मेधा, मेघ, युग, उदक, वध, गुहा, भाग, इव, स्तव, सुवर्ण, भंग, युध एते दंडादिगणे पठिताः सन्ति। तेभ्यः सर्वेभ्यः अपि तद अर्हति, तद लब्धुं योग्यो भवति इत्यर्थे एभ्यः सर्वेभ्यः अपि यत् प्रत्ययः भवति। यत् प्रत्यय यतनित् कितना अस्ति, तो अत्र आदिवृद्धिः न भविष्यति। एभ्यो यत् स्यात् दण्डम् अर्हति, दण्ड्यः, अर्घम् अर्हति, अर्घ्यः, वधम् अर्हति, वध्यः। एतेषां प्रयोगाणां सिद्धिं पश्यामः। दण्डम् अर्हति इत्यर्थे दण्ड अम् इत्यस्मात् दण्डादिभ्यो यत् इति यत् प्रत्यये अनुबन्धलोपे
प्रातिपदिकत्वात् सुप्लुके। दंड ये यचिवं द्वारा भैसंज्य यस्येति चे द्वारा अकार लोपे। दंडे स्वादिकार्यकरणेन दंडे इति सिद्धं भवति। अर्घम अर्थात पूजा विधि। पूजायाः यह विधि अस्ति तस्य नाम अस्ति अर्घ्यः। तो अर्घम अर्हति इत्यर्थे यत् प्रत्यय दंडादिभ्यो यत् अनुबंधलोपे अर्घ्य प्रातिपदिकत्वात् सुपोधातु इति सुब्लुकी। अर्घ्य अमित्यस्य लुक् भवति भत्वात् अकारलोपे अर्घ्य स्वादिकार्यकरणेन अर्घ्यः इति रूपं सिद्धं भवति। वधम लब्धुम अर्हति इत्यर्थे यत् प्रत्यये दंडादिभ्यो यत् अनुबंधलोपे प्रातिपदिकत्वात् सुपोधातु इति सुब्लुकी। अत्र वधमिति अत्यत्रापि अम् अस्ति, द्वितीयान्तम् अस्ति न, अर्घम वधम दंडम सर्वे द्वितीयान्ताः सन्ति, तो द्वितीयान्तेभ्यः अर्हति इत्यर्थे भवति। तो सुब्लुकी अमित्यस्य भत्वात् यचिवं द्वारा भैसंज्य यस्येति चे द्वारा अकारस्य लोपे स्वादि कार्य करणेन बध्य अर्थात मृत्युदंड योग्य है इति रूपं सिद्धं भवति। एवमेव मुसलम लब्धुमर्हति मुसल्यः इभं लब्धुमर्हति इभ्यः कस्यः कशम मधुपर्कं लब्धुं योग्यः भवति। मधुपर्क्यः युगं लब्धुं योग्यः भवति। युग्यः मेध्यः उदक्या कृषि स्तव्यो देवः इत्यादयः अपि जातव्यः। अर्थात एतानि उदाहरणानि अपि दंडादिगणे पठितानि एतानि अपि उक्तेनैव सूत्रेण सेत्स्यन्ति। अग्रे सूत्रं वर्तते तेन निर्वृत्तम्। एतद् एकमेव सूत्रं। तेन इति एकं तृतीयान्तं पदं, निर्वृत्तम् इति प्रथमान्तं पदम्। तो तृतीयान्त विधि सूत्रमस्ति। एतेन सूत्रेण अपि ठञ् इति क्रियते, अतः विधि अस्ति। एतस्य अर्थः अस्ति तृतीयान्तात्। तेन इति कर्ण तृतीया अस्ति अत्र। तेन इति कर्ण तृतीयान्तात् कालवाचकात् निर्वृत्तम् इत्यर्थे ठञ् प्रत्ययः स्यात्। एनानिवृत्तम् आन्निकम्। एन् भवति दिनम्। एनानिवृत्तं किमपि भवति कार्यं तदुच्यते आह्निकं कार्यम्। एहन टा इत्यस्मात् तेन निवृत्तम् इति ठञ् प्रत्यय अनुबन्धलोपे प्रातिपदिक संज्ञा सुपोधातु प्रातिपदिक इति टा इत्यस्य लुकि ठ इत्यस्य ठस्य के द्वारा एकादेशे तदितेश्चामादे इति ठञ् यित्वात् आदिवृद्धौ आहनिक यचिवं द्वारा भैसंज्य अल्लोपो नदी अल्लोपो अनः अनः अकार लोपः भवति। एतेन भैसंजक अनित्यस्य अकारस्य लोपः केवलम् वर्णसम्मेलन करणेन आह्निक स्वादिकार्यम् आह्निकम् इति रूपं सिद्धं भवति। एवमेव एतेन सूत्रेण मासेन निर्वृत्तं मासिकम्, अर्धमासेन निर्वृत्तं अर्धमासिकम्, संवत्सरेण निर्वृत्तं सांवत्सरिकम्, पक्षेण निर्वृत्तं पाक्षिकम्, सप्ताहेन निर्वृत्तं साप्ताहिकम्, मुहूर्तेन निर्वृत्तं मौहूर्तिकम्। एतानि अपि उदाहरणानि सिद्धानि भविष्यन्ति। अत्र विशेषे अस्ति चातुरार्थिक प्रकरणे तेन निर्वृत्तम् इति सूत्रं पठितमासीत्। तत्र तेन इति कर्तृतृतीयानुकरणम् आसीत्, परन्तु अत्र करणतृतीयायाः अनुकरणम् अस्ति। एतद् अतिरिक्तम् अत्र कालात् इत्यस्यापि अधिकारे आयाति। अतः अत्र तेन इति कथनेन करणतृतीयान्त कालवाचक प्रातिपदिकस्य ग्रहणं क्रियते। निर्वृत्तम् इत्यस्य अर्थः निर्वर्तितम् इति उभयत्रापि एतस्य अर्थः समानः अस्ति। अस्तु, नमो नमः। अग्रिमं प्रकरणं स्वीकृत्य वयं पुनः मिलामः।